श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। एकोनविंशः सर्गः। एकोनविंशः सर्गः। कृच्छ्रगतसीतोपमाः। कृच्छ्रगतसीतोपमाः। तस्मिन्नेव ततः काले। तस्मिन्नेव ततः काले। राजपुत्री त्वनिन्दिता। राजपुत्री त्वनिन्दिता। तस्मिन्नेव ततः काले। तस्मिन्नेव ततः काले। राजपुत्री त्वनिन्दिता। राजपुत्री त्वनिन्दिता। रूपयौवनसम्पन्नम्। रूपयौवनसम्पन्नम्। भूषणोत्तमभूषितम्। भूषणोत्तमभूषितम्। रूपयौवनसम्पन्नम्। रूपयौवनसम्पन्नम्। भूषणोत्तमभूषितम्। भूषणोत्तमभूषितम्। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता। रूपयौवनसम्पन्नम् भूषणोत्तमभूषितम्। ततो दृष्ट्वैव वैदेही। ततो दृष्ट्वैव वैदेही। रावणं राक्षसाधिपम्। रावणं राक्षसाधिपम्। ततो दृष्ट्वैव वैदेही। ततो दृष्ट्वैव वैदेही। रावणं राक्षसाधिपम्। रावणं राक्षसाधिपम्। प्रावेपतवरारोहा। प्रावेपतवरारोहा। प्रवाते कदली यथा। प्रवाते कदली यथा। प्रावेपतवरारोहा। प्रावेपतवरारोहा। प्रवाते कदली यथा। प्रवाते कदली यथा। ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपम्। प्रावेपतवरारोहा प्रवाते कदली यथा। आच्छाद्योदरमूरुभ्याम्। आच्छाद्योदरमूरुभ्याम्। बाहुभ्यां च पयोधरौ। बाहुभ्यां च पयोधरौ। आच्छाद्योदरमूरुभ्याम्। आच्छाद्योदरमूरुभ्याम्। बाहुभ्यां च पयोधरौ। बाहुभ्यां च पयोधरौ। उपविष्टा विशालाक्षी। उपविष्टा विशालाक्षी। रुदन्ती वरवर्णिनी। रुदन्ती वरवर्णिनी। उपविष्टा विशालाक्षी। उपविष्टा विशालाक्षी। रुदन्ती वरवर्णिनी। रुदन्ती वरवर्णिनी। आचाद्योदरमूरुभ्यां बाहुभ्यां च पयोधरौ। उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी। दशग्रीवस्तु वैदेही। दशग्रीवस्तु वैदेही। रक्षितां राक्षसीगणैः। रक्षितां राक्षसीगणैः। दशग्रीवस्तु वैदेही। दशग्रीवस्तु वैदेही। रक्षितां राक्षसीगणैः। रक्षितां राक्षसीगणैः। ददर्श सीतां दुःखार्तां। ददर्श सीतां दुःखार्तां। नावं सन्नामि वार्णवे। नावं सन्नामि वार्णवे। ददर्श सीतां दुःखार्तां। ददर्श सीतां दुःखार्तां। नावं सन्नामि वार्णवे। नावं सन्नामि वार्णवे। दशग्रीवस्तु वैदेही रक्षितां राक्षसीगणैः। ददर्श सीतां दुःखार्तां। नावं सन्नामि वार्णवे। असंवृतायामासीनां असंवृतायामासीनां धरण्यां संशितव्रतां। धरण्यां संशितव्रताम्। असंवृतायामासीनां असंवृतायामासीनां धरण्यां संशितव्रतां। धरण्यां संशितव्रताम्। छिन्नां प्रपतितां भूमौ छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः। शाखामिव वनस्पतेः। छिन्नां प्रपतितां भूमौ छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः। शाखामिव वनस्पतेः। असंवृतायामासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः। मलमण्डलदिग्धाङ्गीं मलमण्डलदिग्धाङ्गीं मण्डनार्हाममण्डितां। मण्डनार्हाममण्डितां। मलमण्डनदिग्धाङ्गीं मलमण्डलदिग्धाङ्गीं मण्डनार्हाममण्डितां। मण्डनार्हाममण्डितां। मृणाली पङ्कदिग्धेव मृणाली पङ्कदिग्धेव विभाति न विभाति च। विभाति न विभाति च। मृणाली पङ्कदिग्धेव मृणाली पङ्कदिग्धेव विभाति न विभाति च। विभाति न विभाति च। मृणाली पङ्कदिग्धेव मृणाली पङ्कदिग्धेव विभाति न विभाति च। विभाति न विभाति च। मलमण्डनदिग्धाङ्गी मण्डनार्हाममण्डितां मृणाली पङ्कदिग्धेव विभाति न विभाति च। समीपं राजसिंहस्य समीपं राजसिंहस्य रामस्य विदितात्मनः। रामस्य विदितात्मनः। समीपं राजसिंहस्य समीपं राजसिंहस्य रामस्य विदितात्मनः। रामस्य विदितात्मनः। सङ्कल्पहय संयुक्तैः सङ्कल्पहय संयुक्तैः यान्तीमिव मनोरथैः। यान्तीमिव मनोरथैः। सङ्कल्पहय संयुक्तैः सङ्कल्पहय संयुक्तैः यान्तीमिव मनोरथैः। यान्तीमिव मनोरथैः। समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहय संयुक्तैः यान्तीमिव मनोरथैः। शुष्यन्तीं रुदतीमेकां शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां। ध्यानशोकपरायणां। शुष्यन्तीं रुदतीमेकां शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां। ध्यानशोकपरायणां। दुःखस्यान्तम् अपश्यन्तीं दुःखस्यान्तम् अपश्यन्ती रामां राममनुव्रतां। रामां राममनुव्रतां। दुःखस्यान्तम् अपश्यन्तीं दुःखस्यान्तम् अपश्यन्ती रामां राममनुव्रतां। रामां राममनुव्रतां। शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तम् अपश्यन्ती रामां राममनुव्रतां। वेष्टमानां तथाविष्टां वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव। पन्नगेन्द्रवधूमिव। वेष्टमानां तथाविष्टां वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव। पन्नगेन्द्रवधूमिव। धूप्यमानां ग्रहेणेव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना। रोहिणीं धूमकेतुना। धूप्यमानां ग्रहेणेव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना। रोहिणीं धूमकेतुना। वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव। रोहिणीं धूमकेतुना। वृत्तशीलकुले जाताम्। वृत्तशीलकुले जाताम्। आचारवति धार्मिके। आचारवति धार्मिके। वृत्तशीलकुले जाताम्। वृत्तशीलकुले जाताम्। आचारवति धार्मिके। आचारवति धार्मिके। पुनः संस्कारमापन्नाम्। पुनः संस्कारमापन्नाम्। जातामिव च दुष्कुले। जातामिव च दुष्कुले। पुनः संस्कारमापन्नाम्। पुनः संस्कारमापन्नाम्। जातामिव च दुष्कुले। जातामिव च दुष्कुले। वृत्तशीलकुले जाताम्। आचारवति धार्मिके। पुनः संस्कारमापन्नाम्। जातामिव च दुष्कुले। अभूतेनापवादेन। अभूतेनापवादेन। कीर्तिं निपतितामिव। कीर्तिं निपतितामिव। अभूतेनापवादेन। अभूतेनापवादेन। कीर्तिं निपतितामिव। कीर्तिं निपतितामिव। आम्नायानामयोगेन। आम्नायानामयोगेन। विद्यां प्रशिथिलामिव। विद्यां प्रशिथिलामिव। आम्नायानामयोगेन। आम्नायानामयोगेन। विद्यां प्रशिथिलामिव। विद्यां प्रशिथिलामिव। अभूतेनापवादेन कीर्तिं निपतितामिव। आम्नायानामयोगेन विद्यां प्रशिथिलामिव। सन्नामिव महाकीर्तिं। सन्नामिव महाकीर्तिं। श्रद्धामिव विमानिताम्। श्रद्धामिव विमानिताम्। सन्नामिव महाकीर्तिं। सन्नामिव महाकीर्तिं। श्रद्धामिव विमानिताम्। श्रद्धामिव विमानिताम्। प्रज्ञामिव परीक्षीणाम्। प्रज्ञामिव परीक्षीणाम्। आशां प्रतिहतामिव। आशां प्रतिहतामिव। प्रज्ञामिव परीक्षीणाम्। प्रज्ञामिव परीक्षीणाम्। आशां प्रतिहतामिव। आशां प्रतिहतामिव। सन्नामिव महाकीर्तिं। श्रद्धामिव विमानिताम्। प्रज्ञामिव परीक्षीणाम्। आशां प्रतिहतामिव। आयतीमिव विध्वस्ताम्। आयतीमिव विध्वस्ताम्। आज्ञां प्रतिहतामिव। आज्ञां प्रतिहतामिव। आयतीमिव विध्वस्ताम्। आयतीमिव विध्वस्ताम्। आज्ञां प्रतिहतामिव। आज्ञां प्रतिहतामिव। दीप्तामिव दिशं काले। दीप्तामिव दिशं काले। पूजाम् अपहृतामिव। पूजाम् अपहृतामिव। दीप्तामिव दिशं काले। दीप्तामिव दिशं काले। पूजाम् अपहृतामिव। पूजाम् अपहृतामिव। आयतीमिव विध्वस्ताम्। आज्ञां प्रतिहतामिव। दीप्तामिव दिशं काले। पूजाम् अपहृतामिव। पद्मिनीमिव विध्वस्ताम्। पद्मिनीमिव विध्वस्ताम्। हतशूरां चमूमिव। हतशूरां चमूमिव। पद्मिनीमिव विध्वस्ताम्। पद्मिनीमिव विध्वस्ताम्। हतशूरां चमूमिव। हतशूरां चमूमिव। प्रभामिव तमोध्वस्ताम्। प्रभामिव तमोध्वस्ताम्। उपक्षीणाम् इवापगाम्। उपक्षीणामिवापगाम्। प्रभामिव तमोध्वस्ताम्। प्रभामिव तमोध्वस्ताम्। उपक्षीणाम् इवापगाम्। उपक्षीणामिवापगाम्। पद्मिनीमिव विध्वस्ताम्। हतशूरां चमूमिव। प्रभामिव तमोध्वस्ताम्। उपक्षीणामिवापगाम्। वेदीमिव परामृष्टाम्। वेदीमिव परामृष्टाम्। शान्ताम् अग्निशिखामिव। शान्तामग्निशिखामिव। वेदीमिव परामृष्टाम्। वेदीमिव परामृष्टाम्। शान्ताम् अग्निशिखामिव। शान्तामग्निशिखामिव। पौर्णमासीमिव निशाम्। पौर्णमासीमिव निशाम्। राहुग्रस्त। राहुग्रस्तेन्दुमण्डलाम्। राहुग्रस्तेन्दुमण्डलाम्। पौर्णमासीमिव निशाम्। पौर्णमासीमिव निशाम्। राहुग्रस्तेन्दुमण्डलाम्। राहुग्रस्तेन्दुमण्डलाम्। प्रेतीमिव परामृष्टाम् शान्तामग्निशिखामिव पौर्णमासीमिव निशाम् राहुग्रस्तेन्दुमण्डलाम्। उत्कृष्टपर्णकमलाम्। उत्कृष्टपर्णकमलाम्। वित्रासितविहङ्गमाम्। वित्रासितविहङ्गमाम्। उत्कृष्टपर्णकमलाम्। उत्कृष्टपर्णकमलाम्। वित्रासितविहङ्गमाम्। वित्रासितविहङ्गमाम्। हस्तिहस्तपरामृष्टाम्। हस्तिहस्तपरामृष्टाम्। आकुलां पद्मिनीमिव। आकुलां पद्मिनीमिव। हस्तिहस्तपरामृष्टाम्। हस्तिहस्तपरामृष्टाम्। आकुलां पद्मिनीमिव। आकुलां पद्मिनीमिव। उत्कृष्टपर्णकमलाम् वित्रासितविहङ्गमाम् हस्तिहस्तपरामृष्टाम् आकुलां पद्मिनीमिव। पतिशोकातुरां शुष्काम्। पतिशोकातुरां शुष्काम्। नदीं विस्रावितामिव। नदीं विस्रावितामिव। पतिशोकातुरां शुष्काम्। पतिशोकातुरां शुष्काम्। नदीं विस्रावितामिव। नदीं विस्रावितामिव। परया मृजया हीनाम्। परया मृजया हीनाम्। कृष्णपक्षनिशामिव। कृष्णपक्षनिशामिव। परया मृजया हीनाम्। परया मृजया हीनाम्। कृष्णपक्षनिशामिव। कृष्णपक्षनिशामिव। पतिशोकातुरां शुष्काम् नदीं विस्रावितामिव परया मृजया हीनाम् कृष्णपक्षनिशामिव। सुकुमारीं सुजाताङ्गीं। सुकुमारीं सुजाताङ्गीं। रत्नगर्भगृहोचितां। रत्नगर्भगृहोचितां। सुकुमारीं सुजाताङ्गीं। सुकुमारीं सुजाताङ्गीं। रत्नगर्भगृहोचितां। रत्नगर्भगृहोचितां। तप्यमानामिवोष्णेन। तप्यमानामिवोष्णेन। मृणालीमचिरोद्धृतां। मृणालीमचिरोद्धृतां। तप्यमानामिवोष्णेन। तप्यमानामिवोष्णेन। मृणालीमचिरोद्धृतां। मृणालीमचिरोद्धृतां। सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृतां। गृहीता मालितां स्तम्भे। गृहीता मालितां स्तम्भे। यूथपेन विना कृतां। यूथपेन विना कृतां। गृहीता मालितां स्तम्भे। गृहीता मालितां स्तम्भे। यूथपेन विना कृतां। यूथपेन विना कृतां। निःश्वसन्तीं सुदुःखार्तां। निःश्वसन्तीं सुदुःखार्तां। गजराजवधूमिव। गजराजवधूमिव। निःश्वसन्तीं सुदुःखार्तां। निःश्वसन्तीं सुदुःखार्तां। गजराजवधूमिव। गजराजवधूमिव। गृहीता मालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव। एकया दीर्घया वेण्या। एकया दीर्घया वेण्या। शोभमानामयत्नतः। शोभमानामयत्नतः। एकया दीर्घया वेण्या। एकया दीर्घया वेण्या। शोभमानामयत्नतः। शोभमानामयत्नतः। नीलया नीरदापाये। नीलया नीरदापाये। वनराज्या महीमिव। वनराज्या महीमिव। नीलया नीरदापाये। नीलया नीरदापाये। वनराज्या महीमिव। वनराज्या महीमिव। एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्या महीमिव। उपवासेन शोकेन। उपवासेन शोकेन। ध्यानेन च भयेन च। ध्यानेन च भयेन च। उपवासेन शोकेन। उपवासेन शोकेन। ध्यानेन च भयेन च। ध्यानेन च भयेन च। परिक्षीणां कृशां दीनां। परिक्षीणां कृशां दीनां। अल्पाहारां तपोधनां। अल्पाहारां तपोधनां। परिक्षीणां कृशां दीनां। परिक्षीणां कृशां दीनां। अल्पाहारां तपोधनां। अल्पाहारां तपोधनां। उपवासेन शोकेन ध्यानेन च भयेन च। परिक्षीणां कृशां दीनां अल्पाहारां तपोधनाम्। आयाचमानां दुःखार्तां। आयाचमानां दुःखार्तां। प्राञ्जलिं देवतामिव। प्राञ्जलिं देवतामिव। आयाचमानां दुःखार्तां। आयाचमानां दुःखार्तां। प्राञ्जलिं देवतामिव। प्राञ्जलिं देवतामिव। भावेन रघुमुख्यस्य। भावेन रघुमुख्यस्य। दशग्रीवपराभवम्। दशग्रीवपराभवम्। भावेन रघुमुख्यस्य। भावेन रघुमुख्यस्य। दशग्रीवपराभवम्। दशग्रीवपराभवम्। आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव। भावेन रघुमुख्यस्य दशग्रीवपराभवम्। समीक्षमाणां रुदतीमनिन्दितां। समीक्षमाणां रुदतीमनिन्दितां। समीक्षमाणां रुदतीमनिन्दितां। समीक्षमाणां रुदतीमनिन्दितां। सुपक्ष्मताम्रायत शुक्ललोचनां। सुपक्ष्मताम्रायत शुक्ललोचनां। सुपक्ष्मताम्रायत शुक्ललोचनां। सुपक्ष्मताम्रायत शुक्ललोचनां। अनुव्रतां राममतीव मैथिलीम्। अनुव्रतां राममतीव मैथिलीम्। अनुव्रतां राममतीव मैथिलीम्। अनुव्रतां राममतीव मैथिलीम्। प्रलोभयामास वधाय रावणः। प्रलोभयामास वधाय रावणः। प्रलोभयामास वधाय रावणः। प्रलोभयामास वधाय रावणः। समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मताम्रायत शुक्ललोचनाम्। अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे कृच्छ्रगत सीतोपमा नाम एकोनविंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।